शब्दः हलन्त शब्दः इति। तत्पश्चात् उपपदविभक्त्यः वयं पठितवन्तः। शोभनं मन्ये अस्ति भवतां न? तर्हि एकवारम् अहं पुनः स्मारणम् अत्र भवतां कारयामि। वयं वर्णमालां पठित्वा तत्र स्वरभेदः, स्वराणां कति भेदाः, ह्रस्वदीर्घप्लुत व्यञ्जनानि त्रयस्त्रिंशत्, स्वराः त्रयोदश, वर्गीयाणि 25, अवर्गीयाणि 8, अयोगवाः 4, जीवमूलीयाः उपपद्मानीयः 2 अपि अत्र न भवतः, तदा तत्र 48 अथवा 48 लौकिकसंस्कृतसाहित्ये वर्णाः भवन्ति। ततः परं वयं महेश्वरसूत्राणि पठितवन्तः, 14 महेश्वरसूत्राणि। तस्मिन् अकुः विसर्जनीयानां कण्ठः, ततः पश्चात् उच्चारणस्थानानि, अकुः विसर्जनीयानां कण्ठः, इषुयशानां तालु, ऋटुरषाणां मूर्धा, धृतुलसानां दन्ताः, उपपद्मानीयानां मूष्ठौ, एदैतोः कण्ठतालु, ओदौतोः कण्ठौष्ठं, वकारस्य दन्तौष्ठं, नासिकानुस्वारस्य ञमङ्गलनानां नासिका च इत्यादिकं वयं पठितवन्तः। ततः परं पठितवन्तः पदस्य किमस्ति, किं भवति पदं। संस्कृते यावत् पर्यन्तं पदं संज्ञा न भवति तावत् न तु ते सुबन्ताः भवन्ति न तिङन्ताः भवन्ति। नाम शब्दरूपाणां धातुरूपाणां च यावत् पर्यन्तं पदसंज्ञा न भवति तत्र तेषां पदं न कुर्मः तावत् पर्यन्तं तस्य महत्त्वं न विद्यते। तस्मिन् सुबन्तं सुप् प्रत्ययाः येषाम् अन्ते सन्ति तादृशानि नाम शब्दरूपाणि, तिङन्तं तिङ् प्रत्ययाः येषाम् अन्ते सन्ति तादृशाः तिङन्तशब्दाः। तिङ् 18 सन्ति। तत्र परस्मैपदम्, आत्मनेपदं तथा च उभयपदभेदेन धातवः अथवा क्रिया अथवा वर्ब अथवा तिङन्तानि त्रिधा भवन्ति। नित्यं परस्मैपदी, नित्यम् आत्मनेपदी तथा च उभयपदी। अनन्तरं शब्देषु आगच्छामः तदा तु वयं द्विविधाः शब्दाः, अजन्ताः शब्दाः, हलन्ताः शब्दाः, तेषु अपि अकारान्त इकारान्त ऋकारान्त इत्यादिकं नाम अजन्त पुल्लिङ्ग शब्दाः, ततः परम् अजन्त स्त्रीलिङ्ग शब्दाः, अजन्त नपुंसकलिङ्ग शब्दाः, तथैव हलन्त शब्देषु अपि हलन्त पुल्लिङ्ग शब्दाः, हलन्त स्त्रीलिङ्ग शब्दाः, हलन्त नपुंसकलिङ्ग शब्दाः। यतोहि पूर्वं वयं पठितवन्तः, अतः किञ्चित् शीघ्रम् अस्य अहं पुनस्मारणं कारयामि। वारं वारं तस्य किञ्चित् शीघ्रं भवति चेत् तस्य स्मरणे भवति तत् सर्वम्। एतत् सर्वं वयं दृष्टवन्तः। उपपदविभक्तिः चलति स्म। यत् पदं विभक्तेः समीपे अस्ति तत् भवति उपपदविभक्तिः। तस्मिन् विभक्तिः द्विधा, कारकविभक्तिः, उपपदविभक्तिश्च। कर्ता कर्म संप्रदान अपादान अधिकरणं च एतान् अधिकृत्य या विभक्तिः भवति सा विभक्तिः कारकविभक्तिः उच्यते। किन्तु यत्र पदानां सामीप्यत्वात् न कश्चित् पदं भवति, तस्य पदस्य समीपता कारणात् या विभक्तिः भवति तत्र निर्दिष्टा भवति, तस्याः नामस्ति उपपदविभक्तिः। वयं तत्र परितः, अभितः, समया, निक्षा, हा, प्रति इत्यादीनां विभक्तीनां प्रयोगं तत्र दृष्टवन्तः न। अनन्तरम् अद्य वयं पठिष्यामः सः योगे तृतीया विभक्तिः। अत्र सह भवतु, साकं भवतु, सार्धं भवतु अथवा समं भवतु, एतेषां सर्वेषां योगे तत्र तृतीया विभक्तिः भवति। कथमिति वयं पश्यामः। यथा पिता बालक, मूलशब्दः अस्ति बालक, सः गच्छति, तर्हि मूलशब्दः बालक, किन्तु अत्र सः अस्ति। सः इत्यस्मात् कारणात् अत्र तृतीया विभक्तिः भविष्यति बालक बालकेन। यतोहि बालक इति प्रातिपदिकम् अस्ति, अस्य तत्र प्रथमायामेव एकवचने अस्ति, अतः तृतीया एकवचने अत्र प्रयोगः भविष्यति। पिता बालकेन सह गच्छति। द्वितीयं वाक्यमस्ति पिता मित्रं। यदि नपुंसकलिङ्गवाक्यं भवति तदपि तृतीयातः आरभ्य तथैव भवति, समानमेव। तर्हि पिता मित्र सह क्रीडति, पिता मित्रेण सह क्रीडति। अत्रापि नाम किम् अभवत्? मित्र मित्रेण एवं तत्र अभवत्। अग्रे अस्ति पिता बालिका।
बालिका इत्यस्य तत्र तृतीया विभक्ति एकवचने कुर्मः तदा बालिकया, रमा रमया, राधा राधया, सीता सीतया। तर्हि पिता बालिकया सह पठति, रामः सीतया सह वनं गच्छति, नारायणः लक्ष्म्या सह तिष्ठति। अग्रे अस्ति पिता भगिनी भगिन्या भगिन्या सह जल्पति, पिता भगिन्या सह जल्पति। शीघ्रमेव रक्षाबंधन कार्यक्रमः आसीत् न, पितुः भगिनी आगता एव आसीत् न, तर्हि तत्र पितृस्वसा, तर्हि पिता भगिन्या सह जल्पति, वार्तालापं करोति। भगिनी भगिन्या, नदी नद्या, घटी घट्या, शोधनी शोधन्या, लेखनी लेखन्या। कुत्र सह भवतु अथवा एतस्मिन् स्थाने साकं भवतु अथवा सार्धं भवतु अथवा समं भवतु, किमपि भवतु, अत्र एतेषां योगे तत्र तृतीया विभक्तेः प्रयोगः भवति। का विभक्ति भवति तत्र? तृतीया विभक्तिः भवति। आम्, इदानीं वयं अत्र चलामः अग्रे न। तर्हि भवन्तः अवगतवन्तः वा न? अवगतवन्तः। तर्हि सः समं साकं सार्धम् एतेषां योगे तृतीया विभक्तेः कथं प्रयोगः भवति इति एकम् एकं वाक्यं भवन्तः वदन्तु। भवन्तः केन सह गच्छन्ति कुत्र? यथा अहं मात्रा साकं आपणं गच्छामि, मित्रेण सह गच्छामि। हाँ, वदतु भवती पुनः। अहं मित्रेण सह गच्छामि। मित्रेण सह गच्छति, अस्तु। अन्यः? गच्छामि गच्छामि। समीचीनं समीचीनम्। अहं जनकेन सह हाटं गच्छामि। हाटकं गच्छति, अस्तु। अग्रे? अहं भगिन्या सह विश्वविद्यालयं गच्छामि। भगिन्या सह गच्छति, अस्तु। अन्यः? अहं मित्रेण सह विश्वविद्यालये गच्छामि। विश्वविद्यालयं गच्छामि, मित्रेण सह विश्वविद्यालयं गच्छामि। अग्रे अन्यः? अहं पुत्र्या सह खेलामि। पुत्र्या सह खेलामि, सम्यक्, समीचीनं। क्रीडामि अपि भवितुं शक्नोति, खेलामि अपि भवितुं शक्नोति। उत्तमम्। अन्यः? रामः लक्ष्मणेन सह गच्छति। रामः लक्ष्मणेन सह गच्छति, शोभनम्। सह इति त्यजन्तु, तत्र साकं सार्धं समम् इत्यपि वदन्तु न। केवल सह के योग में ही तृतीया विभक्ति का प्रयोग नहीं होता है न, तत्र भवन्तः समं साकं सार्धम् इत्यादिकम् अपि योजयन्तु। रामः सीतया सार्धं वनम् अगच्छत्। सीतया सार्धं वनम् अगच्छत्, सम्यक्। अहं मात्रा साकं पाचनं करोमि। चलतु, प्रायः मन्ये सर्वेषाम् अभ्यासः जातः। इदानीं विना योगे अपि तृतीया विभक्तेः प्रयोगः भवति। यदा विना इति पदं भवति तदा एतस्मात् पदकारणात् तत्र तृतीया विभक्ति प्रवर्तिता भवति। एतस्मादेव उच्यते उपपद विभक्तिः। यथा अत्र अस्ति अलङ्कारम्, अलङ्करणम्, अलङ्कारम्, अत्र न अलङ्कारः अलङ्कारम् अथवा तो देवः अलङ्कारः विना न शोभते। अलङ्कार इति पदमस्ति, एतस्मात् कारणात् अत्र तृतीया विभक्ति एकवचनं भविष्यति, यतोहि इतः विना योगेन सः अस्य प्रयोगः। अतः अलङ्कारेण विना न शोभते, देवः अलङ्कारेण विना न शोभते। तत्रैव अस्ति अग्रे मन्दिरम्। देवः मन्दिरम् इत्यस्य तृतीया एकवचनं कुर्मः तदा मन्दिरेण। देवः मन्दिरेण विना न प्रसीदति, न प्रसन्नः भवति।
अग्रे तथैव अस्ति माला। देवः माला विना न राजते, तर्हि माला मालया। एवम् अत्र अस्ति। यदि तत्रैव तत्र स्त्रीलिङ्गे नाम ईकारान्ते स्त्रीलिङ्गे भविष्यति देवः कूपी अथवा मालया घंटी। मालया प्रसीदति। मालया अत्र तु अभवत् घंटी विना न प्रसीदति। घंटी भवति खलु घंटा घंटा घंटी इत्यादिकं तत्र नेता वादनं मालया कृत्वा। विना न प्रसीदति। किं नेता मालया विना न प्रसीदति। एतेषाम् अत्र विना यथा तत्र सः समं साकं सार्धम् इत्यादिकं इत्यादीनां प्रयोगं कृतवन्तः तथैव अत्र भवति न। तर्हि भवन्तः वदन्तु। वाक्यानि वदन्तु। शिक्षानायक वदतु। पिता माता पुत्र्या विना न पचति। माता पुत्र्या विना न पचति। मात्रा मात्रा विना गृहं न शोभते। मात्रा विना गृहं न शोभते। सम्यक्। भवन्तः एतेषां नवीनपदानां वाक्यानां लेखनमपि कुर्वन्तु। आनन्दकुमारी कैप्टन महोदय। महोदय, मनुष्याः संस्कारेण विना न शोभन्ते। मनुष्याः संस्कारेण विना न शोभन्ते। सम्यक्, समीचीनं पदम्। अभिषेक महोदय। संस्कारं संस्कारः संस्कारेण तत्र तृतीया। शिक्षकः बिना छात्र न शोभते। शिक्षकेण विना छात्राः न शोभन्ते। दीपक महोदय। शोभते एकवचने, शोभते जीवनः शोभेते शोभन्ते। भवान् एकवचने वदतु। शिक्षकः छात्रेण विना न शोभते। जी वदतु वाक्यं। जीवनः महोदय जीवनः इदानीं धनेन विना न जीवनः जीवनः न जीवनं जीवनं धनेन विना न राजते न शोभते। अच्छा। यस्यास्ति वित्तं स न राजते। नागरिकाः सभ्यतया विना न शोभन्ते। किं महोदय? अहं वदामि। नागरिकाः सभ्यतया विना न शोभन्ते। शब्दतया विना न शोभन्ते। शब्दतया इत्युक्ते किम्? नागरिकाः सभ्यता व अच्छा, संस्कृति सभ्यता इति सभ्यतया अनुशासन। विना। सभ्यता संस्कृति न संस्कृति। जी अस्तु। संस्कृत्या विना या सभ्यतया विना। सम्यक्, समीचीनं। जी। विजयकुमारी महोदय। भीमः गदया ताडयति। न, अत्र विना कुत्र अस्ति? वाक्यं विना समीचीनं। जलं विना मीना न जीवति। एतदपि वाक्यं जलेन समीचीनं, किन्तु अत्र उपयुक्तं नास्ति। विना योगे द्वितीया तृतीया पञ्चमी भवति, किन्तु आरम्भे अत्र तृतीयां पठामः, अतः तृतीयाम् उपयुञ्जे एव वाक्यानि वदन्तु। जलेन विना न शोभते। न जीवति। मीनः जलेन विना जीवितः न भवति अथवा जीवनं न धारयति। जी। गौरव महोदय। आचार्य विद्यालय विना न चलते। आचार्यः विद्यालये विना न चलति। अस्तु, चलतु अग्रे चलामः। अधुना वयम् अत्र वर्णपरिभाषा मध्ये पठिष्यामः। का अस्ति वर्णपरिभाषा? न वर्णं पठितवन्तः तत्र, किन्तु वर्णपरिभाषा का इति ज्ञानं नासीत्। अक्षरं खलु वर्णस्य परन्नामोच्यते बुधैः। नक्षरतीति परब्रह्माक्षरन्धीभिरुच्यते।
अक्षरं खलु वर्णस्य अपरं नाम उच्यते बुधैः। तर्हि बुधैः विदुषैः विद्वद्भिः विद्वद्भिः अथवा बुद्धिमान् जनैः समस्तपदं वदामः तदा न विदुषैः बुधैः वैयाकरणैः विद्वद्भिः वर्णस्य अपरं नाम वर्णस्य द्वितीयं नाम अक्षरं खलु उच्यते अक्षरम् इति उच्यते। इत्युक्ते बुध जनाः विद्वांसः वर्णस्य एकम् अपरं नाम भिन्नं नाम अक्षरम् इत्यपि वदन्ति। किमर्थं वदन्ति? न क्षरति इति परब्रह्माक्षरं धीभिरुच्यते। धीभिः न क्षरतीति परब्रह्म इति संज्ञा विधीयते। नाम यस्य क्षरणं न भवति तद्भवति परब्रह्म। यथा ब्रह्मणः क्षरणं न भवति तस्य क्षयः न भवति, तथैव वर्णमालायां सर्वसूक्ष्मतमा या इकाई अस्ति वर्णः अस्ति। वर्णस्यापि भेदं वयं कर्तुं न शक्नुमः। कस्यामपि वर्णमालायां भवति वर्णः, वर्णमपि वयं तत्र तस्य भेदं कर्तुं न शक्नुमः। तदर्थमेव अस्ति यस्य क्षरणं न भवति यस्य नाशः न भवति सः अस्ति परब्रह्मम्। अतः वर्णस्यापि क्षरणं न भवति, तस्मात् अक्षरम् इत्यपि संज्ञा अस्ति उच्यते। अग्रे आगच्छामः। पाणिनीय शिक्षानुसारम् अद्य वयं वर्णानां विषये पठिष्यामः। तत्र किम् अस्ति? नवस्वराः 33 व्यञ्जनानि। कति अभवन्? द्वाचत्वारिंशत् 240 अथवा 240 वर्णाः तत्र अभवन्। 33 + 9 42 पाणिनीय शिक्षानुसारं। किन्तु लौकिक संस्कृत व्याकरणे पश्यामः तदा कति वर्णाः? 48 अष्टचतुर्दश न 840 अथवा 840। या इदानीं वयं अद्य तृतीयः भेदः एकः अस्ति। एकः ग्रन्थः पाणिनीय शिक्षा अस्ति। जनाः वदन्ति यत् पाणिनी मुनिना अस्य ग्रन्थस्य रचना कृता। अत्र वयं त्रिषष्टि चतुष्षष्टि अष्टाध्यायी नाम महोदय किं 63 64 त्रिषष्टि चतुष्षष्टि 63 64 वर्णः भवति। तु तत्र पठिष्यामः महोदय उक्तवान्। किं शिक्षे भवती किं वदति? अहं वदामि यत् पाणिने न कृतवान्, मतलब पाणिनि ग्रन्थस्य रचनां न कृतवान्। कः लेखकः? पाणिनीय शिक्षायाम्। अच्छा, पाणिनीय कदाचित् शिक्षा सम्भवतः विस्मरामि अहमपि। मम स्मरणे नासीत्, तथापि अहं चिन्तितवान् यथा याज्ञवल्क्यशिक्षा अथवा अन्य एवं भवति, तदर्थम् उक्तवान्। न चलतु, भवतु, तद्विस्मरन्तु। पाणिनीयः न कृतवान्, अनन्तरम् अहमपि दृष्ट्वा सूचयिष्यामि। तु अत्र कति वर्णाः, मुख्यविषयः अत्र अस्ति कति वर्णाः भवन्ति। महोदय अहं ज्ञातवती पिङ्गलाचार्यः रचितवान्, पिङ्गलाचार्येण कृतवान्। अच्छा, एवं। पिङ्गलाचार्य छन्दशास्त्रं रचितवान्। छन्दसः शास्त्रस्य पाणिनीय शिक्षा अपि। अस्तु, तर्हि वयम् अनन्तरम् एतस्मिन् विषये चर्चां करिष्यामः। यतोहि तत्तु छन्दः शास्त्रविषये तु अस्ति। पिङ्गलः छन्दशास्त्रस्य वर्णनं नाम कृतवान्, रचनां कृतवान्। किन्तु पाणिनीयशिक्षायाः कः इत्यस्मिन् इदानीं सन्देहः। अहं लिखितवती, अहं दर्शयामि वीडियो माध्यमेन। पिङ्गलाचार्यः सम्बद्धः ऋग्वेदेन
तथा पाणिनिशिक्षायां रचितवान्। अस्तु। बट अस्य नाम पाणिनीय कथं भवति? चलतु एतस्मिन् विषये अनन्तरं चर्चां करिष्यामः। सः विषयः मुख्यः नास्ति। मुख्यः विषयः अत्र वर्णः। कति वर्णाः भवन्ति? न पाणिनिशिक्षा अत्र न पाठ्यते। पाणिनिशिक्षायाः यदा पाठनं भविष्यति तदा अहमपि सज्जतां कृत्वा आगमिष्यामि। मुख्यविषयः अत्र अस्ति वर्णः, वर्णभेदः। तर्हि अत्र पाणिनीयशिक्षानुसारं केवलम् अत्रैव एतावदेव अस्ति यत् पाणिनीयशिक्षानुसारं 63 अथवा 64 वर्णाः भवन्ति। 63 और 64 न 63 64 वर्णाः शम्भुमते मताः। शम्भुमतानुयायिनः ये सन्ति तेषां मतानुसारेण 63 63 अथवा 63 64 अथवा 64 64 वर्णाः सन्ति। कुत्र सन्ति? प्राकृते संस्कृते चापि स्वयं प्रोक्ता स्वयंभुवा। स्वयंभुवा मनुना स्वयमेव प्रोक्ताः, स्वयमेव उक्तवान् यत् प्राकृते अपि अस्ति संस्कृते अपि अस्ति। केवलं संस्कृते नास्ति न? इदानीं तर्हि 63 64 वा वर्णाः अत्र सन्ति। ते के? इदानीं प्रश्नः आगच्छति। अत्र पश्यामः स्वरा 21 स्वराः। तत्र 21 स्वराः भवन्ति। ते के? तस्मिन् विषये अग्रे द्रक्ष्यामः। व्यञ्जनानि 33 अस्मिन् कस्यचिदपि सन्देहः नास्ति। सर्वत्र व्यञ्जनानि प्रायः 33 एव। भेदः कुत्र? स्वरेषु भेदः अस्ति। कुत्रचित् 9, कुत्रचित् 13, अत्र आगतवान् 21। अयोगवाः 4 प्रायः सर्वत्रापि भवन्ति। कुत्रचित् गणना द्वयस्य न भवति, तदा तत्र केवलम् अयोगवाः 2। अत्र अन्यथा 4 एव। मूलरूपेण 4, केवलं गणना न भवति। भाई हमको काम नहीं है, हम क्यों आपको लेंगे? तो जिसको काम नहीं रहता है 2 लोगों को हटा देते हैं। जीवा मूल्य उपदमाने, चलो भागो यहाँ से, तुम्हारा ज्यादा काम नहीं ना, हम जितने हैं एतेनैव कार्यं चालयिष्यामि। तु अवशिष्टम् अवशिष्टाः अवशिष्टौ 2, तत्र केवलम् अनुस्वारः विसर्गः, द्वयोः सर्वत्र प्रयोगः भवति न। एतेषां प्रयोगं विना किमपि कर्तुं न शक्नुमः, अतः आवश्यकता भवति। अनन्तरम् अत्र नवीनाः यः ये आगताः ते सन्ति 4 यमाः। 4 यमाः के इति वयं द्रक्ष्यामः। यथात्र अस्ति स्वराः स्वयं राजन्ते इति स्वराः। तु अत्र पश्यामः तदा आ इ उ रि इत्येते 4 वर्णाः ह्रस्वदीर्घप्लुतभेदात् 12 सन्ति। नाम 12 एतेषां भेदः भवति। कथम्? आ इ उ रि 4 वर्णाः ह्रस्वदीर्घप्लुत, ह्रस्वकारः दीर्घाकारः प्लुताकारः, ह्रस्व इकारः दीर्घ इकारः प्लुत इकारः, ह्रस्व उकारः दीर्घ उकारः प्लुत उकारः, ह्रस्व ऋकारः दीर्घ ऋकारः प्लुत ऋकारः। एवं प्रकारेण अत्र 12 भेदाः, चतुर्गुणकं 3 12 भेदाः अभवन्। अनन्तरं यदा पश्यामः ए ओ ऐ औ एते 4 वर्णाः, तत्र एतेषां यतोहि ह्रस्वाभावः भवति न, यथा लृकारस्य ह्रस्वाभावः भवति तथैव अत्रापि संयुक्तदीर्घस्वराः सन्ति, अतः एतेषां ह्रस्वः वर्णः न, ह्रस्वभेदः न भवति। तर्हि दीर्घप्लुत चतुर्गुणकं 2 कति अभवन्? 4 दूना 8। अत्र 8 भवन्ति, 8 भेदाः एतेषां ह्रस्वाभावात्। अनन्तरम् अत्र आगच्छति दृकारस्य एते एकः एव भेदः स्वीकुर्वन्ति। नाम पाणिनीयशिक्षायां प्लुतभेदं न स्वीकुर्वन्ति। तत्र पाणिनीयव्याकरणानुसारं पश्यामः, अत्र पाणिनीयशिक्षा न, पाणिनीयव्याकरणानुसारं पश्यामः तदा तत्र लृकारस्य 12 भेदाः उक्ताः सन्ति न, 12। ह्रस्व अनन्तरं दीर्घ न भवति, प्लुत भवति। उदात्त अनुदात्त स्वरित कति अभवन्? 3 दूना 6 न। अनन्तरम् अनुनासिक अननुनासिक भेदद्वयम् अपि भवति, अतः 12 भेदाः अभवन्।
किन्तु अत्र केवलं ऋकारः एव ह्रस्वः एव इति एते स्वीकुर्वन्ति। तर्हि द्वादश अष्ट कति अभवन्? विंशतिः। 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 इतोपि एकः ऋकारः कति अभवन्? एकविंशतिः। एकविंशतिः। सम्यक्। तर्हि ऋकारस्य एकः भेदः अ इ उरि एतेषां द्वादश, इ उ ऐ औ एतेषामपि एतेषाम् 8 अष्ट। अत्र पश्यन्तु ह्रस्व अ इ उ रि, दीर्घस्वरेषु आ इ उ रि ए ओ ऐ औ, ऋतुस्वरेषु पश्यामः तदा अ इ उ रि ए ओ ऐ औ। व्यञ्जनानि ककाराद् आरभ्य मकारपर्यन्तं स्पर्शाख्याः पञ्चविंशतिः वर्णाः भवन्ति। बहुवारम् अहम् उक्तवान् अस्मि कातः माकादयो मावसानाः स्पर्शाः, का आदयः मावसानाः, मा यत्र समाप्तिर्भवति। तो कातः मा पर्यन्तं पञ्चवर्गाः सन्ति। पञ्चवर्गेषु प्रत्येकं वर्गे पञ्चवर्णाः सन्ति। कवर्गे क ख ग घ ङ, चवर्गे च छ ज झ ञ, टवर्गे ट ठ ड ढ ण, तवर्गे त थ द ध न, पवर्गे प फ ब भ म। पा फा बा भा मा एवं न वक्तव्यम्, अन्यथा तत्र दीर्घ व्यञ्जन भविष्यति। अन्तस्थाः चत्वारः, यणोऽन्तस्थः इत्यनेन सूत्रेण यवरल अन्तस्थ संज्ञा भवति। ऊष्मवर्णाः शल ऊष्माणः इत्यनेन सूत्रेण श ष स ह, एते चत्वारः वर्णाः ऊष्मसंज्ञकाः। अन्तस्थाः एतेषां वायोः प्राणवायोः सहायता नाम आवश्यकता न्यूना भवति। अन्तः एव अन्तस्तादेव तेषाम् उच्चारणं भवति य व र ल, अतः अन्तस्थाः। ऊष्मसंज्ञकाः किमर्थम्? एतेषां वर्णानाम् उच्चारणेन ऊष्मा बहिः आगच्छति। नाम अधिक ऊष्मायाः आवश्यकता भवति। अतः अन्यवर्णान् वदिष्यन्ति चेत् ऊर्जा भवतां शीघ्रं नष्टा न भविष्यति। किन्तु एतेषां चतुर्वर्णानां हासः करोति न कश्चित्, तदा अधिकस्य ऊर्जायाः आवश्यकता भवति। रावणः बहु बलशाली आसीत्, बलिष्ठः आसीत्, तदा बहुकालं यावत् तत्र हसति स्म। सर्वे तथा हासं कर्तुं न शक्नुवन्ति, यतोहि ऊष्मा तथा ऊर्जा अधिका नास्ति। अथवा कश्चित् कर्तुं शक्नोति वा अत्र? न महोदय। नाना महोदय, भवत्याः नाना महोदय कर्तुं शक्नोति? न न महोदय, अहं तु न कर्तुं शक्नोमि। अहं चिन्तितवान् भवती वदति नाना महोदय कर्तुं शक्नोति। मातामह। इतोपि हाँ, तत्र अनुस्वार महोदय, विसर्गो क में हलन्त आवश्यकम्। किं? क हलन्त आवश्यकम् अस्ति किं व्यञ्जनवर्णे? कुत्र? अत्र सर्वत्रापि केवलम् उच्चारणार्थम् अत्र आकारः भवति। संस्कृतवर्णेषु प्रत्याहारम् अथवा माहेश्वरसूत्रेषु पश्यामः सर्वत्रापि हलन्तयुक्तम् अस्ति। हिंदी में केवल आपको का पूरा मिलेगा, उसमें आ जोड़ करके। संस्कृते मूल वर्णः अस्ति हलन्तयुक्तम् एव, केवल इसको उच्चारण नहीं कर सकते हैं। आधा का आप नहीं उच्चारण कर सकते हैं, अतएव अत्र उसमें आकार जोड़ देते हैं। महोदय, हलन्त में व्यञ्जनवर्णं कथं भविष्यति? स्वरवर्णम् अस्ति। अरे स्वराणां तु सहायता तत्र स्वतन्त्राः ते, किन्तु व्यञ्जनाः परतन्त्राः, के हाथ पैर नहीं है तो स्वरों की सहायता स्वीकार करते हैं ना। उसमें भी आ का, आ समझिए लाठी है, आकार का चिन्ह क्या होता है? छोटे आ का कोई चिन्ह नहीं है ना, इसलिए इसमें कुछ चिन्ह नहीं है, व्यंजन को हटा देता है, तो भाग यहाँ से। यत् अधा अस्ति अर्ध स्वरस्य चिन्हम् अत्र ना, ये जो हलंत वाले जितने चिन्ह हैं इनको भगा देता है, विस्थापयति। चलन्तु अग्रे चलामः। अयोगाः चत्वारः, एतस्मिन् विषये वयं पठितवन्तः। बारं तत्र तदेव वक्तुम् आवश्यकता नास्ति। येषां योगः न विद्यते प्रयोगं वहन्ति, प्रयोगः अस्ति, जोड़ नहीं है, उनमें मिलाएंगे नहीं, लेकिन कहे इनका प्रयोग होता है इसलिए इनको रख लो ना। विश्वविद्यालय के कहे नहीं है, लेकिन
इनसे काम पड़ता रहता है तो इनसे इनको मिला के रखिए न। परिवार के नहीं है वदन्ति न परिवारस्य नास्ति किंतु एतस्य प्रयोगः भवति तेन सह कार्यम् अस्ति, अतः इनको मिला के रखिए, कार्यम येन अग्रे चलेत, जो तथैव अत्रापि अस्ति। योग नहीं है न तु स्वरेषु एतेषां महोदय योगः न। महोदय संस्कृत भाषायां अयोगवाह विना भाषा अपि न प्रवर्तते, बिना विसर्गः विना अनुस्वारं भाषा अपि न प्रवर्तते। हाँ तदेव तु तो न, अयोगवाह तो हाँ तदर्थमेव तु संस्कृत भाषायां अयोगवाहाः तो वहन्ति। अयोगवाह तो बहु महत्वपूर्ण। तदर्थमेव तु तेषां योगः व्यञ्जने तेषां सुनतु स्वरेषु। योगः न विद्यते, योगः न विद्यते, अस्य अर्थः कः? योगः न विद्यते, योगः सर्वत्र दृश्यते। कुत्र न भवती तदेव तु कुत्र अस्ति, न तु स्वरेषु माहेश्वरसूत्रं पठितवती, तत्र अनुस्वारः विसर्गः अस्ति, सर्वत्र पृथक् एतेषां प्रयोगः अस्ति, वर्णेषु अत्र पदेन नास्ति। सह, पदेन सह। भवती यदा पदं निर्माति तदा तत्र प्रयोगः भवति न, तदर्थं तु प्रयोगं वहन्ति, वहाँ प्रयोग हो रहा है उनका न, योग जी। नहीं है कहीं भी इनका, न तो स्वरेषु भेदः न तो व्यंजन, मुख्य रूपेण वोवेल कॉन्सोनेंट भेदः अस्ति न। जी हाँ तो तदेव अस्ति अत्र, येषां योगः न विद्यते, जोड़ नहीं, इसीलिए कह रहे हैं आपके परिवार से नहीं है, ऑफिस में कार्य नहीं करते हैं किंतु इनसे काम लगता रहता है, इसलिए इनको मिला के चलना है, तो जोड़ के चलना है न। तदेव वदति अत्रापि, काम के आदमी है न, प्रयोगः प्रयोगं वहन्ति, तदर्थं वाहः न, वाहकः इति योजनेन अयोगवाहः। इनको हटाना नहीं है, लेकिन बता देना है कि हाँ ये हमारे साथ नहीं है, मतलब नहीं है लेकिन काम पड़ता रहता है, इसलिए इनको ले लिए हैं ना। घर के परिवार के सदस्य नहीं है किंतु उनसे काम पड़ता रहता है, काम धाम में हमारे सहयोग करते हैं, इसलिए इनको परिवार का बना लिए हैं। कश्चित बहिष्ठात् कमपि आनयति न गृहम। मेरा कहने का मतलब बिना इनके योग के काम ही नहीं चलता। हाँ तो संस्कृत तदेव भाषा तु न, में ये शाम योगः नास्ति, जोड़ नहीं है लेकिन प्रयोग है इनका। बहु महत्वपूर्ण सन्ति। चलन्तु अग्रे चलामः। इदानीं यमः के वर्गेषु आद्यानां चतुर्णां पंचमे परे पूर्व सदृशः वर्णः यमः इति उच्यते। अब इसमें बताएं क्या है, बहुत ज्यादा बहु अधिकम् अत्र मस्तिष्कस्य प्रयोगं न कुर्वन्तु, केवलं कुं कुं गुं गुं एते चत्वारः सन्ति, एतेषां प्रयोगः लौकिक संस्कृत साहित्ये न भवति, वेदे एव भवति। यदा वेदं पठिष्यन्ति तदा भवन्तः ज्ञास्यन्ति। ये वैदिकाः सन्ति ते जानन्ति, ये न जानन्ति, ज्ञातुम् इच्छा अस्ति चेत् वेदं पठन्तु न, अधिकस्य अधिकं फलं, तदा तत्र ज्ञास्यन्ति। तत्र केवलम् एतावदेव कुं कुं गुं गुं चत्वारः एते यमाः। इदानीं महेश्वरसूत्राणि यथात्र वयं दृष्टवन्तः, कश्चिदेकः महेश्वरसूत्राणाम् उच्चारणं कुर्यात्, अनन्तरम् अग्रे चलिष्यामः। इन्दिरा कृष्णन् महोदय उच्चारणं करिष्यति। इंदिरा महोदय, सोनाली महोदय, अहम् उच्चारयामि। अस्तु, मधुबाला महोदय। जी। आ ई ऊर्ण रिल ऋ ए औंग ऐ औच है बरट लण यम गण नम जवय घट दश जब घट दश खप छटत चट तब कपय शश शर हल इति माहेश्वराणि सूत्राणि। अस्तु इति माहेश्वर सूत्राणि। चलन्तु इदानीं वयम् अग्रे चलिष्यामः। अद्य लट् लकारस्य प्रयोगं पश्यामः। तत्र धातुः अस्ति वन्द धातुः, कथम् एतेषां प्रयोगः भवति, कथं योगं वहन्ति, एतस्मिन् विषये पूर्वं पश्यामः, तदनन्तरम् अग्रे चलिष्यामः। अत्र अस्ति अत्र अस्ति प्रथमपुरुषः, मध्यमपुरुषः, उत्तमपुरुषः। तर्हि त्रयः कति पुरुषाः भवन्ति? 3 पुरुष होते हैं। अब भवताम् एवं प्रश्नः न भवेत्, महोदय अत्र महिला किमर्थं न कृतवन्तः? प्रथम महिला, मध्यम महिला, उत्तम महिला,
एतस्मिन् विषये वैयाकरणाः वदिष्यन्ति न सर्वतः पुरुषः एव किमर्थं प्रश्नः तु भवितुं शक्नोति स्म न किन्तु एतस्मिन् विषये यदि जिज्ञासा अस्ति तदा वैयाकरणाः वदिष्यन्ति यद् नियमः भवति कश्चित् खलु नियमः यः अस्ति तेन अनुसारेण वयं जानीमः तर्हि अत्र त्रयः पुरुषाः अभवन् प्रथमपुरुषः मध्यमपुरुषः उत्तमपुरुषः त्रीणि वचनानि भवन्ति आङ्ग्ले पश्यामः चेत् सिङ्गुलर् नम्बर् प्लूरल् नम्बर् तत्र केवलं भेदद्वयं भवति संस्कृते भेदत्रयं भवति एकवचनं द्विवचनं बहुवचनं वचनम् इत्युक्ते नम्बर् संख्या एकवचनं नित्यं रूपेण कश्चित् ज्ञानं भवति कश्चित् एकः अस्ति द्विवचने द्वौ स्तः बहुवचने तत्र त्रयः अथवा त्रयाधिकाः कम से कम 3 की आवश्यकता है बहुवचने कम से कम न्यूनातिन्यूनम् अनन्तरम् इतोपि भवितुं शक्नुवन्ति अद्य संख्या का अस्ति 10 द्वादश संख्या बहु न्यूना अस्ति अद्य समय परिवर्तन कारणात् शिक्षकस्य आग्रहः आसीत् वारं वारं तस्य नाम वक्तुमपि न शक्नोमि यद् न आगन्तुं शक्नोमि उक्तवान् यत् कक्षा अस्ति उक्तवान् केवलं चित्रं कर्षयित्वा गच्छतु जानामि कुत्रापि गमने किं भवति अन्ते किन्तु उक्तवान् न एतावत् एकः यः तत्र प्रभारी आसीत् उक्तवान् अद्य अवकाशं करोतु अहम् उक्तवान् अवकाशम् अहं स्वीकृतवान् मध्ये एकः अवकाशः स्वीकृतः अधिकम् अवकाशं स्वीकरिष्यामि चेत् मम कृते समस्या द्वितीयं पूर्वतनं ज्ञानं भवति चेत् विलम्बः भवति स्म अहं किञ्चित् पूर्वं कक्षां स्वीकर्तुं शक्नोमि स्म इदानीम् एतावदेव काले समाप्ता भवति कक्षा अनन्तरं तर्हि पुरुष विषये वयं जानीमः त्रयः पुरुषाः भवन्ति तीन कोटि के पुरुष होते हैं एक प्रथम पुरुषः मध्यम पुरुषः मीडियम जनाः उत्तम पुरुषः उत्तम पुरुषः इत्युक्ते हाई लेवल का आदमी अस्ति तर्हि कः अस्ति सः अहं तत्र अहं भावना अहंकारः अहंकारः एतस्मात् अहं कौन है मैं न अहम् इति भवति तेनेन योगः भवति उत्तम पुरुषस्य वदन्ति न पहला स्थान किसने पाया प्रथम स्थानं सः प्राप्तवान् अथवा किन्तु अहं तावत् सम्यक् सज्जतां न कृतवान् अन्यथा अहम् आगन्तुं शक्नोमि स्म अत्र अहंकारः अपि अस्ति न द्वितीयं तस्य अपेक्षा वदति यत् श्रेष्ठता अस्ति केवलम् अहम् उत्तमः अस्मि तस्य अपेक्षया सज्जतां न कृतवान् केवलं तर्हि अहम् आवां वयम् अहम् इत्युक्ते मैं आवां हम दोनों वयं हम सब इति अभवत् उत्तम पुरुषे मध्यम पुरुषे यतोहि अहं पृष्ठभागात् चलामि येन तत्र समस्या न भवति शीघ्रं वयं ज्ञातुं शक्नुमः अनन्तरम् आगच्छति मध्यम पुरुषः मध्यम पुरुषे किं भवति मध्यम पुरुषे तुम मीडियम लोग है ना तुम त्वम युवाम तुम दोनों यूयम तुम सभी मीडियम भवान् अथवा भवती वदिष्यति तदा अहम् आगमिष्यामि तुम दोनों तुम सब मीडियम मध्ये न इदानीम् अहं वदामि उत्तम पुरुषः वदति न उत्तमः कश्चित् वदति अहंकार भावना अस्ति अतः तुम दोनों तुम सब त्वं युवाम यूयम भवन्तः वदिष्यन्ति एकः तदा अहमपि तस्मिन् आगमिष्यामि न अनन्तरं यत् अवशिष्टा ये केपि अवशिष्टाः क्योंकि पहला स्थान प्राप्त करने के लिए बहुत भीड़ रहती है सर्वे प्रथमं स्थानं प्राप्तुम् इच्छन्ति या कापि यथा अद्य प्रतियोगिता आसीत् तत्र सर्वे इच्छन्ति यत् अहमेव प्रथमं स्थानं प्राप्नोमि किन्तु अहम् उक्तवान् अहं यदि अग्रे भविष्यामि तथापि अहं किञ्चित् पृष्ठे भविष्यामि एकं जनं बोधितवान् यत् भवान् एव भविष्यति भवन्तः त्रयः प्रथमं स्थानत्रयं प्राप्स्यन्ति अहं यदि गमिष्यामि तथापि अहं पृष्ठे आगमिष्यामि यतोहि अग्रे गन्तुं मम इच्छा नास्ति केवलं शिक्षकस्य अनुरोधः आसीत् ततः अत्र आगतवान् तत्र नाम लिखित्वा आगतवान् यदि प्रमाणपत्रं मेलिष्यति चेत् सम्यक् अन्यथा आवश्यकता नास्ति तो प्रथमपुरुषे कथनस्य अस्याः भवान्
आप, भवती आप, न तुमको छोड़ करके तुम और मैं, इनको छोड़ करके बाकी सभी सब सर्वे प्रथम पुरुषे वसन्ति। सः सा तत् रामः मोहनः सोहनः रीता गीता सीता मीता राखी विजय कुमारी महोदया मधुबाला महोदया आनंद कुमारी महोदया न सर्वेपि अत्र प्रथम पुरुषे एव सन्ति। पहले लाइन में है न, चिंता मास्तु। तर्हि अत्रापि तथैव भवति, एकवचने द्विवचने बहुवचने च प्रयोगः। मन्ये सर्वेपि अवगतवन्तः उत्तम पुरुष विषये, मध्यम पुरुष विषये, प्रथम पुरुष विषये। अब अन्ये कथं किं बोधयन्ति न जानामि, किन्तु मम किञ्चित् एवमेव हास्पर्यास रूपेण बोधनं भवति। यदा कदा किम् अस्ति न, भवन्तः अपि पाठयिष्यन्ति न, तदा प्रवृत्तिः स्वयमेव उत्पन्ना भवति। एक बार अहम् एकः बालः आसीत्, केजी अथवा नर्सरी एवं कक्षायां पठति स्म प्रयागराजे। महर्षि पतञ्जलि विख्यातः विद्यालयः अस्ति। तत्र प्रवेश परीक्षाम् उत्तीर्णां कुर्वन्ति, तथापि प्रवेशः न भवति यावत् पर्यन्तं सोर्स न भवति कस्यचित् न। धनं तु आवश्यकमेव, धनं दातुं बहवः सिद्धाः सन्ति, किन्तु तथापि प्रवेशः न भवति। तत्रैव एका बालिका पठति स्म, परिचिता आसीत्, ततः पाठयन् आसीत्। एक बार वदन् आसम्, डस्ट्बिन् आगतं मम मनसि। बिन् इत्युक्ते बिन् लो, तत्र देहाती भाषायां वदन् बिन् ल, बिन् ल एका कूड़ा कचरा जो न है सब बिन लिया ना। बिन इकट्ठा करना, डस्ट धूल इत्यादिकं यत्किमपि भवति, डस्ट मध्ये धूल एव न, कचरा यत्किमपि अस्ति, तो जो धूल कचरा इत्यादि को बिन लेता है वही क्या है, डस्ट बिन। तो डस्ट अभवत् आंग्लपदं, बिन इति अस्माकं पदम् अभवत् न इति मम मनसि आगतम्। एवमेव भवन्तः अपि यदा पाठयिष्यन्ति तदा भवतामपि ज्ञानं भविष्यति शनैः शनैः। अत्र आगच्छामः वन्द धातु मध्ये, अन्यथा वन्दना न भविष्यति। वन्द धातु नित्यरूपेण आत्मनेपदी अस्ति। किञ्चित् क्लिष्टं भाति, अहमपि चिन्तयामि यत् एते सम्यक् किञ्चित् न निर्मितवन्तः पाठ्यक्रमं, किन्तु किं कुर्मः, यथा ते निर्मितवन्तः तथैव पाठनं रोचकं भवति। यदा एवं किमपि भवति पठनं पाठनं तदा, किन्तु एतेषामपि ज्ञानम् आवश्यकं रूपाणाम्। आरंभे किन्तु परस्मैपदीनां धातूनां दातव्यम् आसीत्। बहवः परस्मैपदीनां धातूनां रूपरटनं कुर्वन्ति, तत्र रटन्ति, तेषां स्मरणे भवति, किन्तु आत्मनेपदीनां न भवति। अत एव अत्र लट् लकारस्य वन्द धातोः आत्मनेपदीनां रूपम् अस्ति। भक्तः वन्दते, भक्तौ वन्देते, भक्ताः वन्दन्ते। अत्र भक्तः न भवति चेत् केवलं वन्दते, वन्देते, वन्दन्ते, वन्दसे, वन्देथे, वन्दध्वे, वन्दे, वन्दावहे, वन्दामहे। तत्र किम् भवति स्म, यथा पठ धातु अस्ति, पठति पठतः पठन्ति, पठसि पठतः पठथ, पठामि पठावः पठामः। तत्र पठितवन्तः न, तत्र तत्र आत्मनेपदीनां तत्र नव प्रत्ययाः भवन्ति न। आरम्भे एव तस्मिन्नेव ता आतां ध्वं, हास् आतां न, अभ्यासः न भवति, तदर्थमेव हास् आतां ध्वं इट् वै महिं। तर्हि अत्र वन्द धातोः रूपाणि वन्दते, वन्देते, वन्दन्ते, वन्दसे, वन्देथे, वन्दद्वे, वन्दे, वन्दावहे, वन्दामहे। एक बारं वयम् उच्चारणं कुर्मः सर्वेपि मिलित्वा। मिलित्वा नाम मम अहं वदामि पूर्वं, भवन्तः अनन्तरं वदिष्यन्ति। अत्र प्रथमपुरुषस्य अत्र किमपि भवितुं न शक्नोति, केवलम् अत्र अभ्यासार्थमस्ति। तर्हि वन्दते, वन्देते, वन्दन्ते, वदन्तु। वन्दसे, वन्देथे, वन्दध्वे, वन्दे, वन्दावहे, वन्दामहे।
अत्र बहु सङ्गीतपूर्वकं पठनस्य आवश्यकता नास्ति। सङ्गीतपूर्वकं तदा पठामः यदा समयः भवति। न अद्य 5मतमः दिनाङ्कः अस्ति मन्ये। न अतः एव अहं यदा समयः भवति तदा इतोपि अहं वन्दते वन्देते वन्दन्ते अथवा अन्य भिन्नभिन्नलयप्रकारेण गातुं शक्नुमः। समयः नास्ति अतः शीघ्रतायां पठामः। तर्हि एकवारं पूर्णम् उच्चारणं वाक्यं योजयित्वा वदामः। भक्तः वन्दते, भक्तौ वन्देते, भक्ताः वन्दन्ते। वदन्तु। भक्ता वन्दन्ते भक्तो वन्दते भक्ता वन्दन्ते। त्वं वन्दसे युवां वन्देथे यूयं वन्दध्वे। त्वं वन्दसे त्वां वन्दन्ते यूयं वन्दध्वे। अहं वन्दे आवां वन्दावहे वयं वन्दामहे। अहं वन्दे आवां वन्दामहे वयं वन्दामहे। शीघ्रं शीघ्रं पठामः। एकः एकः कश्चित् रूपाणि पठिष्यति, अनन्तरं भवन्तः स्मरणं कुर्वन्तु, यतोहि तावत् समयः अधिकः नास्ति। न मम पाठ्यक्रमः किञ्चित् अधिकं बोधयितुम् अधिकः कालः गच्छति। अहं चिन्तयामि सर्वे वदन्तु, नाम स्वीकरोमि। एक निमेष तो खटर खुटर बहवाह कुर्वन्ति। केचन एव सिद्धाः भवन्ति, नाम लेना नहीं कि वो एकदम दबाएं, तुरंत अनम्यूट करेंगे। केचन भवन्ति नाम लीजिए तब कहीं काम धाम कर रहे थे, अपना बर्तन धुल रहे थे, दबाएंगे आराम से, तब खोलेंगे हाँ महोदय तदा वदन्ति। न अतः एकः एकः कश्चित् वदेत्, येन शीघ्रता अपि भविष्यति। अन्ये म्यूट कृत्वा तेन सह पठन्तु। तर्हि आरम्भं कः करिष्यति? अभिषेक महोदय आरम्भं करोतु। लभ धातुः। हाँ महोदय। फलं लभ्यते फल फले अरे लभ्यते नास्ति फलानि अत्र। लभन्ते। लभ्यते न लभते। शीघ्रता करणीया, आं किन्तु श्रीमान्। अशुद्धोच्चारण पूर्वकं शीघ्रता न। हाँ महोदय। फलं लभते फले लभेते फलानि लभन्ते। त्वं लभसे युवां लभेते यूयं लभद्वे। अहं लभे अवां लभावहे वयं लभामहे। अस्तु, सम्यक् शोभनं। लवदुबाला महोदय सेव धातुः। जी। सेवकः सेवते, सेवकौ सेवेते, सेवकाः सेवन्ते। त्वं सेवसे युवां सेवेथे यूयं सेवध्वे। अहं सेवे आवां सेवामहे वयं सेवामहे। खिद धातुः। वदतु शिक्षा नायक। भगिनी खिद्यते, भगिन्यौ खिद्येते, भगिन्यः खिद्यन्ते। त्वं खिद्यसे युवां खिद्येथे यूयं खिद्यध्वे। अहं खिद्ये आवां खिद्यावहे वयं खिद्यामहे। अग्रे अस्ति ईक्ष धातुः। आनंद कुमारी कैप्टन महोदय। आं महोदय। इक्षते इक्षेते इक्षन्ते इक्षसे इक्ष्येथे इक्ष्यद्वे इक्षे इक्ष्यावहे इक्ष्यामहे। ईक्षावहे ईक्षे ईक्षावहे ईक्षामहे। न क्ष्या इति न योजयामः। चलन्तु वृद्ध धातुः। विजय कुमारी महोदय। नवदिष्यति। गौरव महोदय। वर्तते वर्तेते वर्तन्ते वर्तसे वर्तेते वर्तध्वे वर्थे वर्तावहे वर्तामहे। आवश्यकं नास्ति यत् सर्वे पश्यन्ति एव न। अहं यदा कदा तत्र न अपि दर्शयितुं शक्नोमि। सः धातुः। अग्रे वदिष्यति सोनाली महोदय। सखेति अन्ये म्यूट् कुर्वन्तु। कस्यचित् ध्वनिः आगच्छति, म्यूट् करोतु। सोनाली महोदय भवती वदतु अथवा सुधा महोदय। अहं वदामि महोदय।
सहते सहेते सहन्ते सहसे सहेते सहद्वे सहे सहावहे सहामहे। सम्यक्, बहु शोभनम्। अग्रे अस्ति शुभ धातुः। दीपक महोदय। शोभते शोभेते शुभन्ते शुभसे शोभेथे शुभद्वे शोभे शोभावहे शोभामहे। अत्र आगमनात् पूर्वं शीघ्रमेव वदन्तु, अन्यथा नकल भविष्यति। अहं चिन्तयिष्यामि, भवन्तः दृष्ट्वा वदन्ति। लज्ज धातुः अस्ति। मधुबाला महोदय वदिष्यति। लज्ज धातुः शीघ्रं करोतु महोदय। लजते लजेते लजते लजन्ते न लज्जते लजसे लज्जते लज्जते। लज्जते हम्म लज्जते लजसे लजसे लजेथे लज्जसे न लज्जसे लजथे लज्जसे। लज्जसे लज्जथे लज्जध्वे भवती लज्जे दृष्ट्वा पठतु। लज्जामहे। भवती दृष्ट्वा पठतु। आरम्भात् दृष्ट्वा पठतु। ओके। लज्जते लज्जेते लजन्ते लज्जन्ते लज्जसे लज्जन्ते लज्जसे लज्जेथे लज्जध्वे लज्जे लज्जावहे लज्जामहे। लज्जा न आगच्छति। कंप धातुः। सोनाली महोदय पठिष्यति। कंपते कंपेते कंपन्ते कंपे कंपावहे अरे कंपामहे। भैया, मध्यम हम लोगों को क्यों छोड़ दी भवती? मध्यम पुरुषम किं अपि महोदय? वदतु। अरे हम लोगों को क्यों हाँ, छोड़ दी? तुम लोगों जो हैं। जी महोदय। कंपते कंपेते कंपन्ते प्रथम पुरुष, कंपसे कंपेथे कंपद्वे मध्यम पुरुष, कंपे कंपावहे कंपामहे उत्तम पुरुष। हाँ, किंचित् इतोपि तत्र योजति। धन्यवादः। अयोगवाह अस्ति न एकः विसर्गः, तदपि योजति। पुरुष न प्रथमपुरुषः, मध्यमपुरुषः, उत्तमपुरुषः। लघु लघु प्रयोगः करणीयः केवलं न। आम् महोदय। लघु लघु वाक्यानि वदिष्यन्ति, लघु लघु शब्दान् वदिष्यन्ति न। यथा जलम् आनयतु, सर्वे ज्ञातुं शक्नुवन्ति। जल सभी जान रहे हैं न। चषकं वदतु, चषके जलम् आनयतु। पहली बार नहीं जाने तो बताइए, गिलास बता दीजिए। चषकेन जलं स्वीकरोतु। तो एवं यदा वयं वदामः तदा एकवारं हम एकस्मिन् आपणे गतवान्, पिष्टकम् उक्तवान्। पहली बार पूछा क्या है, मैं बता दिया बिस्किट है। दोबारा गया, पिष्टकं ददातु, बिस्किट निकाल के दे दिए। तो एवमेव भवति। यदा वयं वदिष्यामः तदा ते ज्ञास्यन्ति। चलतु, अत्र धातुः समाप्ता। अजन्त पुल्लिङ्ग शब्दाः इतः आरभ्य वयं श्वः पठिष्यामः न। समयः अपि अतिक्रान्ते। इदानीं कस्यचित् प्रश्नः अस्ति कस्यचित्, तदा भवन्तः प्रष्टुं शक्नुवन्ति। कस्यचित् अस्ति कश्चित् प्रश्नः? न महोदय। वाह, बहु सम्यक्। कल हाँ, कितने बजे? कल कल- 8 कल- बजे। श्वः 8:00 केवलम् अद्यैव आसीत्। अद्य किमस्ति, एकस्यां प्रतियोगितायां गतवान् आसम् धावनं कर्तुं। न धावितवान्, अधावित्वा एव आगतवान्। केवलं समयहानि ममापि अभवत्, भवतामपि अभवत्। किन्तु तत्र उच्यते न, रघुवंशे अस्ति, गुरोः आज्ञा अनुलङ्घनीया एवं कृत्वा एकः अस्ति। तदेव गुरोः आज्ञां प्राप्तवान्, अतः तत्र गतवान्।